इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। पश्चिम एशियायां स्थायी शान्त्यर्थं पाकिस्तानीय राजधान्याम् इस्लामाबादे अमेरिका इरानयोः मध्ये संवादे प्राचलत्। अमेरिकायाः उपराष्ट्रपतेः JD वेन्स् वर्धस्य नेतृत्वे अमेरिकी दलमेकम् इस्लामाबादे एव स्थितमस्ति। भारतदेशे अमेरिकी राजदूतेन सर्जियो गोल्डवर्देन प्रोक्तं यत् अमेरिका देशस्य ऊर्जामन्त्रिणः क्रिस् राइट इत्येतस्य वार्तालापं विदेश सचिवेन विक्रम मिस्री महाभागेन साकं सफलं जातम्। उपवेशनमिदं शान्तिविधेयकः भारते पारितकरण दिशिम् आलक्ष्य सम्पन्नम्। प्रधानमंत्री वरिष्ठ भाजपा नेता नरेंद्र मोदी उक्तवान् यत् शरणार्थिनः पूर्णान् संवैधानिक अधिकारिणां प्राप्स्यन्ति, किन्तु अवैध प्रवेशकाः निष्कासिताः भविष्यन्ति। पश्चिम बंगालस्य कटवा नगरे आयोजितायां जनसभायां सम्बोधयन् श्री मोदी उक्तवान् यत् राज्ये भाजपा प्रशासनस्य संरचनानन्तरं नागरिकता संशोधन अधिनियमस्य अन्तर्गतं नागरिकता प्रदान प्रक्रिया सर्वेषां योग्य अभ्यर्थिनां कृते शीघ्रं क्रियते। तृणमूल कांग्रेस पक्षस्य आलोचनां कुर्वन् श्री मोदी उक्तवान् यत् तस्य 15 वर्षीय शासनं बंगाल नागरिकानां मध्ये केवलं भयम् उत्पन्नम्। भारतदेशः समाज सुधारकं तथा कार्यकर्तारं महात्मानं ज्योतिबा फुले इत्यस्य जयन्ती अवसरे श्रद्धाञ्जलिम् अर्पयत्। असौ 27-उत्तर-18 वर्षे अस्मिन्नेव दिवसे जन्म लब्धवान्। महात्मा फुले स्वपत्नी सावित्री फुले सह स्त्री शिक्षायाः सशक्तीकरणस्य समर्थनं कृतवान्। दिल्ली सर्वकारेण प्रवर्तमान 30-उत्तर-2000 कृते विद्युत् वाहन नीतेः प्रारूपः प्रकाशितः। अस्याः नीत्याः उद्देशः स्वच्छ परिवहनस्य प्रोत्साहनम् इति 30 लक्षरूप्यकाणां न्यूनमूल्यस्य सर्वेषां विद्युत् मानानां कृते मार्गकरस्य पञ्जीकरणं शुल्कस्य च 100% मुक्तिः प्रदास्यते। 30-उत्तर-2000 वर्षे मार्च अन्तिमं दिवसं यावत् मान्या भविष्यति। अस्याः योजनायाः अन्तर्गतं विद्युत्यानानां प्रोत्साहनार्थम् अधिक 90-उत्तर-3 कोटिरूप्यकाणि विनियोजितानि सन्ति। इसरो इति भारतीय अंतरिक्ष अनुसंधान संस्था इत्यनेन गगनयान अभियानस्य कृते द्वितीयः समन्वित वायुपट्टन परीक्षणः आन्ध्रप्रदेशस्य श्रीहरिकोटायां सफलतया सम्पन्नः। एषा प्रणाली मानव उड्डयनकाले अंतरिक्षयात्रिणां यत्र उपवेशनं भवति तस्य क्रू मॉडलस्य सुरक्षित उद्धारं सुनिश्चेतुम् अत्यावश्यकम् अस्ति। केन्द्रीय मन्त्री जितेन्द्र सिंहः अस्य परीक्षणस्य सफल सम्पादनाय इसरो संस्थाम् अभिनन्दितवान्। भारतस्य प्रथमं मानव अन्तरिक्ष उड्डयनम् अग्रिमे वर्षे श्रीहरिकोटायां प्रक्षेपितं भविष्यति। CBI इति केन्द्रीय अन्वेषण अभिकरणेन इच्छा प्रकटिता यत् आरोपी साहिल चौहानः थाईलैंड देशात् सफलतया प्रत्यानीतः। भारतीय ऋतुविज्ञान विभागेन आसाम मेघालय प्रदेशयोः विद्युत् गर्जन समेत्य वृष्टि प्रबलवायोः पूर्वानुमानः अभिव्यक्तः। विभागेन उक्तं यत् कोंकण गोवा ओडिशा तमिलनाडु पुदुचेरी कराईकल प्रदेशेषु उष्ण आर्द्र जलवायुः भविष्यति, यदा तु ओडिशा तटीय आन्ध्रप्रदेश तटीय कर्णाटक प्रदेशेषु च अपि स्थितयः यथावत् एव सन्धारयिष्यति। ऋतुविज्ञान विभागानुसारम् अरुणाचल प्रदेशे आगामिषु 2-3 दिवसेषु गर्जन वृष्टिः संभावना प्रकटिता। विदेश मन्त्रिणा डॉक्टर सुब्रह्मण्य जयशंकरेण प्रोक्तं यत् 345 भारतीय धीवराः ईरान देशात् आर्मेनिया मार्गेण सुरक्षितरीत्या भारतं सम्प्राप्ताः। तेन सामाजिक पटले सूचितं यत् भारतीय धीवराणां ईरान देशान् सुरक्षिततया निष्कासनार्थं तस्य सहयोगाय च आर्मेनिया प्रशासनं प्रति आभारः प्रकटितः इति वार्ताः। धन्यवादाः।